श्रीमूकपञ्चशती आर्याशतकं ध्यानश्लोकं माता मरकतश्यामा मातङ्गी मदशालिनी कुर्यात् कटाक्षं कल्याणीं कदम्भवनवासिनीं सदा शिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां कामाडम्बरपूरया शशिरुचा कम्रस्मितानां त्विषा कामार्यैरनुरागसिन्धुमधिकं कल्लोलितं कुर्वती कामाक्षीति समस्तसज्जननुता कल्याणधात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते कुण्डलिकुमारि कुटिले चण्डिचराचर सवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टं च युवतिबिम्बोष्टम् आर्याशतकं कारणपरचिद्रूपा काञ्चीपुरसीम्नि कामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीनिलयं करधृतकोदण्डभानसृणिपाशं कठिनस्तनभरणमरं कैवल्यानन्द गन्धमवलम्बे चिन्तितफलपरिपोषण चिन्तामणिर्येव काञ्चिनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा कुटिलकचं कठिनकुचं कुन्तस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौम सर्वस्वं पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारं परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यं इन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानां श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आधृतकाञ्चीनिलयाम् आध्यामारूढयौवनाटोपाम् आगमवतं सकलिकाम् आनन्दाद्वैतकन्धलीं वन्ते तुङ्गाभिरामकुचभर शृङ्गारितमाश्रयामि काञ्चीगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तं काञ्चीरत्नविभूषां कामपि कन्धर्पसूतिकापाङ्गीं परमां कलां उपासे परशिववामाङ्गपीठिकासीनां कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम् आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम्
आम्नाय रहस्यमन्तरवलम्बे अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीं निदृश्येन अनुबद्धं मम मानसम् अरुणिम सर्वस्वसम्प्रदायेन अङ्कितशङ्करदेहाम् अङ्कुरितो रोजकङ्कणाश्लेषैः अधिकाञ्चि नित्यतरुणीम् अद्राक्षं काञ्चिदद्भुतां बालां मधुरधनुषा महीधर जनुषानन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्ची मनोमि मनसि च साम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गगनदगनोत्तृमयीम् अम्बुमयीम् इन्दुमयीम् अम्भामनुकम्पमादिमां ईक्षे लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्य धूपकम्पम् पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यम् श्वेतामन्तरहसिते शाता मध्ये च वाङ्मनोतीता शीतालोचनपाते स्फीता कुचतीं निशाश्वती माता पुरतः कदानुकरवै पुरवैरी विमर्दपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीं पुण्या कापि पुरन्द्री पुङ्कितगन्धर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमतनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदाय तनुलेकं तटसीमणिकम्पायाः तरुणिम सर्वस्वमाध्यमद्राक्षम् पौष्टिककर्मविपाकं पौष्पशरं सविदसीं निकम्पायाः अद्राक्षमातयौवनम् अभ्युदयं कञ्चिदर्धशशिमौलेः संश्रितकाञ्चीदेशे सरसिज दौर्भाग्य जाग्रतोत्तंसे संविन्मये विलीये सारस्वत पुरुषकार साम्राज्ये मोदित मधुकर विशिकं स्वादिम समुदाय सारकोदण्डम् आदृत काञ्चीकेलनम् आदिममारुण्यभेदमाकलये उररीकृत काञ्चीपुरीम् उपनिषधरविन्दकुहर मधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीम् उपास्महे शम्भोः येन शिशुदीर्घलोचनम् येन परिपन्ति सन्ततं भजतां एकाम्रनाथजीवितम् एवं पदधूरम् एकमवलम्बे स्मयमानमुखं काञ्चीम् अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुः वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषी काञ्चीदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारम् कुलगिरिपरिभृढकुलैकमणिदीपे वीक्षे महि काञ्चीपुरे विपुलस्तनकलशघरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहं कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः
कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भं कुड्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दं कुङ्कुमशोणैर्निचितं कुशलपतं शम्भुसुकृतसंभारैः अङ्कितकचेन केनचिद् अन्धङ्करणौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम् ऊरीकरोमि सन्ततम् ऊष्मलपालेन लालितं पुंसा उपकम्पम् उचितकेलनम् उर्वीधरवंश सम्भतुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसंलापसारयाथार्थ्यम् पुञ्चितकरुणमुदञ्चित शिञ्चितमणिकाञ्चि किमपि काञ्चिपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनम् लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्धैर्ममास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटीवशं वदीभूता पुरुषत्रितये त्रेधा पुरन्द्रिरूपा त्वमेव कामाक्षी बाधाकरीं भवाब्देः आधाराध्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिन्येव विमृशामः कलयाम्यन्तःशशधर कलयाङ्कितमौलिममलचिद्वलयाम् अलयाम् आगमपीठिनिलयां वलयाङ्गसुन्दरीमम्बां शर्वादिपरमसाधक गुर्वाणीताय कामपीठजुषे सर्वाकृतये शोनिम् अगर्वायास्मै समर्प्यते हृदयम् समया सान्त्यमयूकैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किं नु तादात्म्यं जन्तोस्तव पदपूजन सन्तोषतरङ्गितस्य कामाक्षी पन्धो यदि भवति पुनः सिन्धोरम्बसुभम्बरमीति शिला कुण्डलिकुमारि कुटिले चण्डिचराचर सवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिधाकृतिर्भिधाकृतिः अचिदाकृतिरभिचिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वं शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टं च युवतिबिम्बोष्टं कामपरिपन्ति कामिनी कामेश्वरि कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटि कामाक्षी मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुक चन्द्रसमाभां नमामि कामाक्षीम् अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोगि जीवनोपायैः
नन्दति मम हृदि काञ्चन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्याम् अधिवक्षपीठमङ्घजन्मरिपोः आनन्ददाम्बजेताम् आनङ्गब्रह्मतत्त्वबोधशिराम् ऐच्छिशिपाशाङ्कुशधर हस्तान्तं विस्मयार्हवृत्तान्तम् अतिकाञ्चिनिगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम् मूकोऽपि चटिलदुर्गति शोकोऽपि स्मरति यः क्षणं भवति एको भवति स जन्तुः लोकोत्तरकीर्तिर्येव कामाक्षी पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारधौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलमवलम्बे परिणतिवतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशधर्णकल्पित पदशिल्पां त्वां नमामि कामाक्षी आदिक्षन् मम गुरुराढादीक्षान्ताक्षरात्मिकां विद्यां स्वादिष्टचापदण्डां निदिष्टां येव कामपीठगताम्